ओम श्री गणेशाय नमः। अथ श्री वटसावित्री स्तोत्रम्। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मी त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता श्रीद्वजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्धं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मी त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता श्रीद्वजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्धं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी
तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते। अवियोगस्तथास्माकं भूयाजन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजिता द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं। वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं। कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते। अवियोगस्तथास्माकं भूयाजन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजिता द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं। वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं। कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते। अवियोगस्तथास्माकं भूयाजन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजिता द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं
त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवतु तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवतु तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्
त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता सीद्वजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्धं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता सीद्वजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्धं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवति तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता सीद्वजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्धं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं
ब्रह्माणं च चतुर्मुखम् उपवीतधरं देवं साक्षिसूत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्रह्मणः प्रिया आदित्यवर्णां धर्मज्ञां साक्षिमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहं सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शची लक्ष्मी त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं कृतं जन्म शतैरपि भस्मीभवतु तत्सर्वं वैधव्यं च देहि मे अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूया जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजिता द्विजैः सर्वैः स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते।